नमस्कार सर्वांना मी शुभांगी महेकर कोल्हापूर आज आपण आद्य शंकराचार्य विरचित निर्वाण षटकम हे स्तोत्र ऐकणार आहोत म्हणणार आहोत आणि शिकणार आहोत सहा श्लोक असल्यामुळं याला षटकम असं म्हटलेलं आहे अतिशय सुंदर असं हे स्तोत्र आहे मी कोण ह्या ह्यामध्ये उत्तर सापडे बहुया मनोबुद्ध्यहङ्कारचित्तानि नाहं न श्रोत्र श्रोत्रजिह्वे न च घ्राणनेत्रे न च व्योमभूमि न तेजो न वायुः चिदानन्दरूपः शिवोऽहं शिवोऽहम् न च प्राणसंज्ञो न वै पञ्च न वा सप्तधातुर्न वा पञ्चकोशः न वाक्पाणिपादौ न चोपस्थपायु चिदानन्दरूपः शिवोऽहं शिवोऽहं न मे द्वेषरागौ न मे लोभमोहौ मदो नैव मे नैव मात्सर्यभावः न धर्मो न चार्थो न कामो न मोक्षः चिदानन्दरूपः शिवोऽहं शिवोऽहं न पुण्यन् न पापन् न न दुःखं न मन्त्रो न तीर्थन् न वेदो न यज्ञः अहं भोजनन् नैव भोज्यन्न भोक्ता चिदानन्दरूपः शिवोऽहं शिवोऽहम् न मे मृत्युशङ्का न मे जातिभेदः पिता नैव मे नैव माता न जन्मः न बन्धुर्न मित्रं गुरुर्नैव शिष्यः चिदानन्दरूपः शिवोऽहं शिवोऽहम् निर्विकल्पो निराकाररूपो विभुत्वाच्च सर्वत्र सर्वेन्द्रियाणा न चासङ्गतन् नैव मेयः चिदानन्दरूपः शिवोऽ शिवोऽहम् चिदानन्दरूपः शिवोऽ शिवोऽहम् चिदानन्दरूपः शिवोऽहम् शिवोऽहम्